हरिः ओम् श्री गुरुभ्यो नमः। ओम शुक्लांबरधरो विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। अथ श्रीमन्नारायणीयं ध्यानम्। पीताम्बरधरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधा सहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ओम नमो भगवते वासुदेवाय श्रीकृष्णाय परब्रह्मणे नमः। अथ षट्चत्वारिंशत्तमं दशकं विश्वरूप प्रदर्शनवर्णनम्। अयि देव पुरा किल त्वयि स्वयमुत्थानशयेस्तनन्धये परिजृम्भणतो व्यपावृते वदने विश्वमचष्टवल्लभी पुनरप्यथ बालकैः समम् त्वयि लीला निरते जगत्पते फलसञ्चय वञ्चनकृधा तव मृद्भोजनमूचुरर्भकाः अयि ते प्रलयावधौ विभो क्षितितो यादि समस्तभक्षिणः मृदुपाशनतो रुजा भवेत् इति भीता जननी चुकोपसा अयि दुर्विनयात्मकत्वया किमु मृत्सा भतवत्स भक्षिता इति मातृगिरञ्चिरौ विभो वितथान् त्वं प्रति जज्ञिषे हसन् अयि ते सकलैर्विनिश्चिते विमतिश्चेद्वदनौ विदार्यताम् इति मातृविभत्सितो मुखम् विकसत्पद्मनिभौ व्यदारयः अपि मृल्लवदर्शनोत्सुकां जननीं तां बहुतर्पयन्निव पृथिवीं निखिलान्न केवलं भुवनान्यप्यखिलान्यदीदृशः कुहचिद्वनमम्बुधिः क्वचिदभ्रं कुहचिद्रसातलम् मनुजादनुजाः क्वचित् सुराः ददृशे किन्न तदा त्वदानने कलशाम्बुधिशायिनं पुनः परवैकुण्ठपदाधिवासिनम् स्वपुरश्च निजार्भकात्मकम् कतिधा त्वां न ददर्श सामुखे विकसद्भुवने मुखोदरे ननु भूयोऽपि तथा विधाननः अनया स्फुटमीक्षितो भवान् अनवस्थाञ्जन जगतां बतातनोत् धृततत्त्वधियन्तदाक्षणम् जननीं तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुत बाल पाहि माम् इति श्रीमन्नारायणीये विश्वरूप प्रदर्शनवर्णनं नाम षट्चत्वारिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तचत्वारिंशत्तमं दशकम् उल्लूखलबन्धनवर्णनम्।
एकदा दधिविमाथकारिणीं मातरं समुपसेदिवान् भवान् स्तन्यलोलुपतया निवारयन् अङ्कमेत्य पपिवान् पयोधरौ अर्तपीतकुचकुट्मले त्वयि स्निग्धहासमधुराननाम्बुजे दुग्धमीशदहने परिसृतं धर्तुमाशु जननी जगामते सामिपीतरसभङ्गसङ्गतक्रोधभार परिभूतचेतसाम् मन्थदण्डमुपगृह्य पाटितं हन्त देवथति भाजनं त्वया उच्चलध्वनितमुच्चकैस्तदा सन्निशम्य जननी समादृता त्वद्यशो विसरवत्तदर्श सा सद्य एव दधि विस्तृतं चितौ वेदमार्गपरिमार्गितं रुषा त्वामवीक्ष्य परिमार्गयन्त्यसौ तन्ददर्श सुकृतिन्युलूखले दीयमान नवनीतमोतवे त्वां प्रगृह्य बत भीतिभावना बासुरानन सरोजमाशु सा रोषरूषितमुखी सखी पुरः बन्धनाय रशनामुपाददे बन्धुमिच्छति यमेव सज्जनः तं भवन्तमयि बन्धुमिच्छति सा नियुज्य रशनागुणान् बहून् द्व्यङ्गुलो नमखिलं किलैक्षत विस्मितोत्स्मितसखी जनेक्षितां स्विन्नसन्न वपुषन्निरीक्ष्यताम् नित्यमुक्तवपुरप्यहो हरे बन्धमेव कृपयान्वमन्यथाः स्थीयतां चिरमुलूकले कले त्यागता भवनमेव सा यदा प्रागुलूखलबिलान्तरे तदा सर्पिरर्पितमदन्नवास्थिताः यद्यपाशसुगमो विभो भवान् संयतः किमु सपाशयानयाम् एवमादिदिविजैरभिष्टुतः वातनाथ परिपाहि माङ्गदात् इति श्रीमन्नारायणीये उल्लूखलबन्धनवर्णनं नाम सप्तचत्वारिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अष्टचत्वारिंशत्तमं दशकं यमलार्जुनभञ्जनवर्णनम् मुदा सुरौघैस्त्वमुदारसम्मदैः उदीर्य दामोदर इत्यभिष्टुतः मृदो दुरस्वैरमुलूखले लगन् अदूरतो द्वौ ककुभावुदैक्षताः कुबेरसूनोर्नलकूभराभिधः परो मणिग्रीव इति प्रत्थाङ्गदः महेशसेवाधिगतः श्रियोन्मदौ चिरं किल त्वद्विमुखावखेलताम् सुरापगायां किल तौ मदोत्कटौ सुरापगायत् बहुयौवतावृतौ विवाससौकेलि वरौ स नारदः भवत्पदैकप्रवणो निरैक्षत भिया प्रियालोकमुपार्थवाससं पुरो निरीक्ष्यापि मदान्धचेतसौ इमौ भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् युवामवाप्तौ ककुभात्मताञ्चिरम् हरिं निरीक्ष्याथ पदं स्वमाप्नुतम् इति रीतौ तौ भवदीक्षणस्पृहाम् गतौ व्रजान्ते ककुभौ बभूवतुः
अतन्द्रमिन्द्रद्युयुगम् तथाविधम् समेयुषामन्तरगामिना त्वया तिरायितो लूखलरोधनिर्धुतौ चिराय जीर्णौ परिपातितौ तरु अभाजिषा कीर्तियै यदा त्वया तदैव तद्गर्भतलान्निरेयुषा महाद्विषायक्षयुगेन तत्क्षणात् अभाजि गोविन्द भवानपि स्तवैः इहान्यभक्तोऽपि समेष्यति क्रमात् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादात् भवदङ्घ्रिमागतौ गतौ वृणानौ खलु भक्तिमुत्तमाम् ततस्तरुदारणदारुणारवप्रकम्पि सम्पादिनि गोपमण्डले विलज्जितत्वज्जननी मुखे क्षीणा व्यमुक्षिनन्देन भवान् विमोक्षदः महीरुहोर्मध्यगतो भतार्भकः हरेः प्रभावादपरीक्षतोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां ददात् इति श्रीमन्नारायणीये यमलार्जुन भञ्जन वर्णनं नाम अष्टचत्वारिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ एकोनपञ्चाशत्तमं दशकं वृन्दावनगमनवर्णनम् भवत्प्रभावा विदुरागि गोपाः तरुप्रपातादिकमत्र गोष्ठे अगेतुमुत्पादगणौ विशङ्क्य प्रयादुमन्यत्र मनोविधेनुः तत्रोपनन्दाविदध गोपवर्यः जगौ भवत्प्रेरणयैव नूनम् इत प्रतीच्या विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति बृहद्वनं तत्खलु नन्दमुख्याः विधाय गोष्ठीनमतक्षणेन त्वदन्विदध्वजन् जननी निविष्टगरिष्ट्या नानानुगदा विचेलुः आनो मनोज्ञ ध्वनिधेनुपालीखुर प्रनादान् तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायत मार्गदीर्घ्यम् निरीक्ष वृन्दावनमीश नन्दप्रसूनकुन्द प्रमुखाद्रुमौघम् आमोदभाषाद्वलसान्द्रलक्ष्म्या हरिन्मणिकोटिमपृष्टशोभम् नवाकनिर्व्यूढनिवासभेदेष्व शेषेश गोपेषु सुखाशितेषु वनश्रयङ्गोपकिशोरपाली विमिश्रितः पर्यगलोक खास्त्वम् आरालमार्गागत निर्मलापम् आरालकूजा कृतनर्मलापां निरन्तरस्मेर सरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वम् मयूरकेकाशतलोभनीयं मयूखमाला शबलं मनीनां स्पुरुषमुच्च शृङ्गैः गिरिञ्च गोवर्धन मैक्षथास्त्वं समन्ततो गोपकुमारकैस्त्वं समन्ततो यत्र वनान्तमाघागा
ततस्ततस्तां कुटिलामपक्ष्यः कलिन्दजां राघवतीमि वैखां तथा विहितेऽस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् चरो मत्थकुमारकैस्त्वं समीरे घेगाधिपपागि रोगात् इति श्रीमन्नारायणीये वृन्दावन गमनन् वर्णनन् नाम एकोनपञ्चाशत्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ पञ्चाशत्तमं दशकं वत्सासुरवधवर्णनं बकासुरवधवर्णनं च सरलमधुकृत्वन्ते वृन्दावनेथ मनोहरे पशुपशिशुभिः साकौ वत्सानुपालनलोलुपः अलधरसको देवः श्रीमन् विचेरितधारयन् कवलमुरलीनेत्रं नेत्राभिरामदनुद्युतिः विहितजगदीरक्षल्लक्ष्मीकराम्बुजालालितं तदति चरणत्वन्तौ वृन्दावने त्वयि वामने किमिव न भवौ सम्पत्सम्पूरितं तर्वल्लरी शनिनधरणी गोद्रक्षेत्रादिकं कमलापते विनसतुलभे गान्धारान् देशमीरन शीतले विपुल यमुनातीरे गोवर्धनाचलमूर्तसु ललितमुरलीनादः सञ्चारयन् खलु वात्सकम् क्वचन दिवसे दैत्यन् वत्साकृतिं त्वमुदैक्ष्यताः रपस विलसत्पुच्छौ विच्चायतोऽस्य विलोकयन् किमपि वलितस्कन्धं रन्ध्रप्रतीक्षमुदीक्षितम् तमतचरणे बिभ्रामयन् मुहुरुच्चैः कुहचन महावृक्षे शिशेऽपितक्षतजीवितम् निपतति महादैत्योज्जाद्या दुरात्मनि दक्षिणम् निपतनजवशुन्नः श्रोणि रुहक्षतकानने दिवि परिमिलद्वृन्दारकाः कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे सुरपिलतमामूर्धन्योद्वङ्कुतः कुसुमावली निपतति दवेद्युक्तो बालैः सकेलमुदैरयः जडिति तनुजशेपेनोद्वङ्गतस्तर्मण्डला कुसुमनिकरः सोऽयन्नूनं समेति शनैरितिम् क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पादः पातुं गता भवधातयः चलितकृतं प्रेक्षामासुर्भगं खलु विस्मृतम् क्षितितरकरुच्चेते कैलासशैलमिवापरम् विपति सलिलं गोपौराते भवन्तमभितृतः स किल निखिलन्नग्निप्रज्ञं पुनर्धृतमुत्वमन् तलयुतुमगात्रोट्या कोट्या तथा सुभवान् विभो कलजनभिदा सुञ्जुश्चञ्जुप्रह्यतधारतम् सपति सहजां सन्दृष्टो वामृतां खलु भूतनाम् अनुजमगहमप्यग्रे गत्वा
त्वा प्रतीक्षितुमेव शमननिलयै याते तस्मिन् पगे सुमनोगणे कृतिसुमनो वृन्दावनाद्गृहमय्यताः ललितमुरलीनादं दूरान् निशम्य वधूजनैः त्वरितमुपगम्य राधारूढमोदमुदीक्षितः जनितजननी नन्दानन्दः समीरणमन्दिर प्रतितवसते शौरे दूरीकुरुष्व ममामयान् इति श्रीमन्नारायणीये वत्सारस्वरवर्णनं बकासुरवधवर्णनं चेति पञ्चाशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् पञ्चाशत्तमं दशकम् अघासुरवधवर्णनम् कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिः प्रगेतराम् समावृतो बहुतरवत्समण्डलैः सते मनैर्निरगमतीशजे मनैः विनिर्यतस्तव चरणाम्बुजद्वयाद् उदञ्चितं त्रिभुवनपावनं व्रजः महर्षयः पुलकधरैः कलेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयत्यविरलशाद्वले तले पशून् विभो भवति समं कुमारकैः अघासुरोऽन्यरुणदघाय वर्तनीं भयानकः सपतिशयानकाकृतिः महाचलप्रतिमतनोर्गुहानिभ प्रसारितप्रथितमुखश्च कानने मुखोदरौ विहरणकौतुकाद्गताः कुमारकाः किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरं क्वथत्तनौ पशुपकुले सवत्सके विदन्निदन् त्वमपि विवेशित प्रभो सुहृज्जनौ विशरणमाशु रक्षितुम् गलोदरे विपुलितवश्मणा त्वया महोरगे लुठति निरुद्धमारुते धृतं भवान् विदलितकण्ठमण्डलः विमोचयन् पशून् विनिर्ययौ क्षणं दिवि त्वदुपस्थितं महासुरप्रभवमहो इतु निलीनमञ्जसा नभस्थलेन नृतुरथो जगुत्सुराः सविस्मयैः कमलभवादिभिः सुरैः अनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषी त्वकैर्भवान् तनुत भोजनोत्सवम् विषाणिकामपि मुरलीनितम्बके निवेशयन् कबलधरः कराम्बुजे प्रहासयन् कलवचनैः कुमारकान् बुभोजितत्रिदशगणैर्मुदानुतः सुखाशनन्त्विह तव गोपमण्डले मखाशनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरैर्जगत्पते मरुत्पुरी निलय गदात् प्रपाहि माम् इति श्रीमन्नारायणीये अघासुरवधवर्णनं नाम एकपञ्चाशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्विपञ्चाशत्तमं दशकं ब्रह्मकृतवत्सापहारवर्णनम् अन्यावतारनिकिरेक्ष्व निरीक्ष्यतन्ते भूमातिरेकमभिवीक्ष्य तदाघमोक्षे
ब्रह्मा परीक्षितुमनः स परोक्षभावम् निन्येथ वत्सकगणान् प्रवितित्य मायाम् वत्सान् वीक्ष्य विवशे पशुपोत्करे तान् आनेतु काम इव धातृमतानुवर्ति त्वं सामि भुक्तकबलो गतवांस्तदानीं भुक्तां स्थिरोधितसरोज भवः कुमारान् वत्सायितस्तदनु गोपगणायितस्त्वं शिक्यादिभाण्डमुरलीकवलादिरूपः प्राग्वद्विहृत्य विपिनेषु चिराय सायं त्वं माययाथ बहुधा व्रजमाययाथ त्वामेव शिक्य गवलादिमयं दधानः भूयस्त्वमेव पशुवत्सकबालरूपः गोरूपिणीभिरपि गोपवधूमयीभिः आसादितोऽसि जननीभिरतिप्रहर्षात् जीवं हि कञ्चिदभिमानवशात् स्वकीयं मत्वा तनूज इति रागभरौ वहन्त्यः आत्मानमेव तु भवन्तमवाप्य सूनुं प्रीतय्युर्न कियति वनिताश्च गावः एवं प्रतिक्षण विजृम्भित हर्ष भारन्निशेष गोपगणलालित भूरिमूर्तिं त्वामग्रजोऽपि बुबुधे किल वत्सरान्ते ब्रह्मात्मनोरपि महान् युवयोर्विशेषः वर्षावधौ नवपुरातनवत्सपालान् दृष्ट्वा विवेकमसृणे द्रुहिणे विमूढे प्रादीदृशः प्रतिनवान् मकुटाङ्गदादि भूषांश्चतुर्भुजयुजः सजलाम्बुदाभान् प्रत्येकमेव कमला परिलालिताङ्गान् भोगीन्द्र भोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगिव्यासेवितान् कमलभूर्भवतो ददर्श नारायणाकृतिमसङ्ख्यतमान् निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष्य धाता मायानिमग्नहृदयो विमुमोह यावत् एको बभूविथ तदा कबलार्धपाणिः नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वां नत्वा च नूतवति धातरि धाम याते पूतैः समं प्रमुदितैः प्रविशन्निकेतं वातालयाधिप विभो परिपाहि रोगात् इति श्रीमन्नारायणीये ब्रह्मकृतवत्सापहारवर्णनं नाम 52तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ 53तमं दशकं धेनुकासुरवधवर्णनम् अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सावनमुत्सवेन प्रावर्तथा गोगणपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेऽवतीर्णः तदेव देवारभथास्तदायत् कदापि रामेण समौ वनान्ते वनश्रियौ वीक्ष्य चरन् सुखेन श्रीरामनाम्नः स्वसखस्य वाचा मोदादगाधेनुककाननं त्वम् उत्तालताली निवहे त्वदुक्त्या बलेन धूतेऽथ बलेन दोर्भ्याम् मृदुः खरश्चाभ्यपतत्पुरस्तात् फलोत्करोधेनुकदानवोऽपि
समुद्यतो धैनुकपालनेऽहं कथौ वधं धैनुकमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौघयोद्धारमजीघनस्त्वम् तदीयभृत्यानपि जम्बुकत्वेनोपागतानग्रजसंयुतस्त्वं जम्बूफलानीव तदा निरास्थः तालेषु खेलन् भगवन्निरास्थः विनिघ्नति त्वय्यथ जम्बुकौघं सनामकत्वाद्वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धौ व्यधितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्येति सुरैर्नुतस्त्वं सत्यं फलं जातमिहेतिहासी बालैः समन्तालफलान्यभुङ्क्ताः मधुद्रवसृन्ति बृहन्ति तानि फलानि मेदो भरभृन्ति भुक्त्वा तृप्तैश्च दृप्तैर्भवनं फलौघं वहद्भिरागाः खलु बालकैस्त्वं हतो हतो धेनुक इत्युपेत्य फलान्यदद्भिर्मधुरानि लोकैः जयेति जीवेति नुतो विभोक्त्वं मरुत्पुराधीश्वर पाहि रोगात् इति श्रीमन्नारायणीये धेनुकासुरवधवर्णनं नाम 53तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुष्पञ्चाशत्तमं दशकं काल्यस्य यमुनाहृते निवासस्य कारणवर्णनम् त्वत्सेवोत्कसौभरिर्नाम पूर्वं कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोग लोले ताक्ष्यं ताक्ष्यं साक्षात् दैक्ष्यताग्रे कदाचित् त्वद्वाहन्तं सक्षुतं तृक्षसूनुं मीनं कञ्चित् लक्षयन् सख तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितञ्जाभिमोक्ता तस्मिन् काले कालियः क्ष्वेलदर्भात् सर्पारातेः कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षिप्तस्तत् दूरपम्पयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षा वीक्षिताक्ष्वेलवेगात् पक्षिव्रातः पेतुरभ्रे पतन्तः कारुण्यात्रन् त्वन्मनस्तेन जातं काले तस्मिन् निगता क्षीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युत्थामग्रीष्म भीष्मोत्म तप्ताः गोकोपाला व्याभिपन् क्ष्वेलतोऽयं नश्यत् जीवान् विच्युतान् क्ष्मातले तान् विश्वान् पश्यन्नच्युतत्वं दयार्त्रः प्राप्योपान्तं जीवयामासि तत्र पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्काः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः गावाश्चैवल्लप्तजीवाः क्षणेन स्फीतानन्दास्त्वाञ्च दृष्ट्वा पुरस्तात्
त्रागाववृष सर्वतो हर्ष बाष्पं व्यामुञ्चन्त्यो चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्दः काचिदानन्दमूर्च्छाः आश्चर्योऽयं क्ष्वेलवेगो मुकुन्दे त्यक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तिजीवानपि त्वं मुक्तापाङ्गैरस्तरोहांस्तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोहात्पाया वायुगेहातिवास इति श्रीमन्नारायणीये काल्यस्य यमुनाकृते निवासस्य कारणवर्णनं नाम 54तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ 55तमं दशकं कालीयनर्तनवर्णनम्। अथवारिणघोरतरं फणिनं प्रतिवारयितुं कृतधीर्भगवन् द्रुतमारिथ धीरकनीपतरुं विषमारुदशोषितपर्णचयम् अधिरुह्य पदाम्बुरुहेण च तं निवपल्लवतुल्यमनोज्ञरुचा कृतवारिण दूरतरण्यपतः परिघूर्णितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतः गुरुभारविकम्बि विजृम्भिजला परिमज्यति स्म धनुष్ शतकं तटिनी झटिति स्फुटघोषवती अधिदिक्षु विदिक्षु परीक्षु फित प्रमितोधरवारिनिनाद फरैः उदगादुदगादुरगाधिपतिः त्वदुपान्तमशान्तरुषान्थमनाः फणशृङ्गसहस्रविनिश्रुमरज्ज्वलदग्निगणोग्र विशाम्भुधरं पुरतः फणिनं समलोकयथाः बहुशृङ्गिनमञ्जनशैलमिव ज्वलदक्षि परीक्षरदुक्रविशस् वसनोष्म भरः स महाभुजगः परिदस्य भवन्तमनन्दबलं समवेष्टयदस्फुटचेष्टमहो अविलोक्य भवन्तमदाकुलिते तटकामिनि बालकधेनुगणे व्रजगेहतलेप्य निमित्तशतं समुदीक्ष्य गता यमुनां पशुपाः अखिलेषु विभो भवदीयदशाम् अवलोक्य जिहाशु जीवभरम् फणिबन्धनमासु विमुच्य जवात् उदगं यतः स जुषा भवता अधिरुह्य ततः फणिराजफणान् नृते भवता मृदुपादरुचा कलशिञ्चित नूपुरमञ्जुमिलत् करकङ्कणसङ्कुल संक्वनितं जगृषुः पशुपास्तु दुषुर्मुनयः ववृषुः कुसुमानि सुरेन्द्रगणा त्वयि नृत्यति मारुदगेपते परिपाहि स मां त्वं तान् गतात्
इति श्रीमन्नारायणीये कालीयनर्तनवर्णनं नाम पञ्चपञ्चाशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ षट्पञ्चाशत्तमं दशकं कालीयमर्दने भगवदनुग्रहवर्णनम्। रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्तिथपन्नगे अमरताडितदुन्दुभिसुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतम् परिमथन् पदपङ्करुहाचिरं व्यहरथाः करतालमनोहरम् त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपाथसि फणिपताववसीदति सन्नताः तदबलास्तव माधव पादयोः अयि पुरैव चिराय परिश्रुतत्वदनुभावविलीन हृदोहिताः मुनिभिरप्यनवाप्यपथैस्तवैः नुनुवुरीश भवन्तमयन्त्रितम् फणिवधूगणभक्तिविलोकन प्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युत जीवितः त्वयि समर्पितमूर्तिरवानमत् रमणकं व्रजवारिधिमध्यगं फणिरिपूर्णकरोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैः समम् फणिवधूजनदत्तमणिव्रजज्वलितहारदुकूलविभूषितः तटगतैः प्रमदाश्रुविमिश्रितैः समगताः स्वजनैर्दिवसावधौ निशिपुनस्तमसा व्रजमन्दिरं व्रजितुमक्षम एव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशानुररुन्धसमन्ततः प्रबुद्धितानथ पालय पालये त्यदयदार्तरवान् पशुपालकान् अवितुमाशुपपाथ महानलं किमिह चित्रमयं खलु ते मुखं शिखिनि वर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदिततैर्विभो हर हरे दुरितैः सह मे गदान् इति श्रीमन्नारायणीये कालीयमर्दने भवदनुग्रहवर्णनं नाम षट्पञ्चाशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। Mala Bhagini, you have to start. अथ सप्तपञ्चाशत्तमं दशकं प्रलम्बासुरवधवर्णनम् रामसखः क्वापि दिने कामद भगवन् गतो भवान् विपिनं सूनुभिरपि गोपानां धेनुभिरपि संवृता लसद्वेषः सन्दर्शयन् बलाय स्वैरौ वृन्दावनश्रियौ विमलाम्
काण्डीरैषकपालैः पाण्डीरकमागमो वडं क्रीडन् दावत्तावगनिधनस्पृगायलुर्गोपमूर्तिरदयालुः दैत्य नामा प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यभिजानन्निव तेने समं निबद्ध सौहार्दः वटनिकटे पटुपशु भव्याबद्धं युद्धमाराप्ताः गोपान् विभज्य तन्वन् सङ्गम् भवत्प्रहं भवत्कमपि तद्भववीरं दैत्यं तद्भवगदं मन्यता भगवन् कल्पितविजेतृवहने समरे परयूनकौ श्रमतितरं श्रीरामानमत्तः पराजितो भक्तदाशतां प्रदयन् एवं बहुषु विभूमन् पालेषु वगत्सु वाग्यपानेषु रामविजितफलं यः जघारतं धूरतो भवद्भीत्या तद्धूरं गमयन्तं दृष्ट्वा हलिनिविगितकरिमपरे दैत्यस्वरूपमागात् यत्रूपा सखि भवोऽपि सखितोऽभूत् उच्चतया सैत्यतनहो त्वन्मुखमालोक्य दूरतो रामः विगतभयो विभतभयो दृढमुष्ट्या दृष्टं समतिभिष्टवानेनम् हत्वा दानववीरं प्राप्तं बलमालिङ्गितप्रेम्णा धावन्मिलतोर्युवयः शिरसि कृतं पुष्पृष्टिमागणैः आलम्भो भुवनानं प्रालम्बं निरदमेव मारशयन् कालो विगाय सत्यः लोकां रुचे हरे हरे क्लेशान् इति श्रीमन्नारायणीये सप्तपञ्चाशत्तमं दशकं प्रलम्बावतवर्णनं नाम सप्तपञ्चाशत्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं गोगोपान् You are in mute, Bagni. Bagni, you are in mute. त्वयि विहरणलोले बालजालै प्रलम्ब प्रमथन सविलम्बे देनव स्वैरचाराः तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिनमैषी काक्यमीशां बभूवुः अनधिगतनिधात गौर्य वृन्दावनन्तात् बहिरितमुपयात आननन्देन वस्ताः तव विहरण विषण्णा उष्मलन् ग्रीष्मताप प्रसर विसरदम्बस्याकुला तम्भमापुः तदनु सहसहाये दूरमन्वि
दूरमन्वीक्ष्य शौरे गलितशरणिमुञ्जन् मुञ्जारण्यसञ्चातके खेतं पशुकुलमभिवीक्ष्य क्षिप्रमाणेतुमारा त्वयि गतवती हि सर्वतोऽग्निर्जृम्भे सकलहरिति दीप्ते घोरबाङ्कार भीमे शिखिनि विहित मार्गार्धदग्धायु अर्ताः अकः भुवन बन्धो पाहीति सर्वे शरणमुपगतस्त्वां तापः तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु क्वनु तव दहनोऽसौ कुत्र मुञ्चाटवीसा सपति विवृतिरेते हन्त पाण्डीरदेशे जय जय तव माया केयमीशेति तेषाम् नुतिभिरुदि दहासो बद्धनाना विलासः पुनरपि विपिनान्ते प्राचर पाटलादिप्रसव निकर मात्र ग्रह्य गर्मानुभावे त्वयि विमुखमिवोच्चैस्तापभारौ वहन्तं तव भजन वहन्त पङ्कमुच्चोषयन्तं तव भुज वधुदञ्च भूरितेज प्रवाहं तपसमयमनैशीर्यामुनेषु स्थलेषु तदनु जलतजाले त्वत्वपुस्तुल्यभाभिः विकसत मलिविद्युत्पीतवासो विलासैः सकल भुवन बाजाम् हर्षता वर्षवेला क्षितिधर गुहरेषु स्वैरवासीन्यशयनैषीः कुहरतलनिविष्टं त्वां गरिष्ठं गरीन्द्रः शिखिकुलनवकेका काकुपि स्तोत्रकारी स्फुटकुट जगदम्ब स्तोम पुष्पाञ्जलिञ्च प्रविदधनु भेजे देव गोवर्धनोऽसौ अथ शरदमुपेतान् तां भवद्भक्तचेतः विमलसलिलपूरा माययन् काननेषु दृढममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम् इति श्रीमन्नारायणीये गोपानां दावाग्निमोक्षवर्णनं नाम अष्टपञ्चाशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ एकोनषष्टितमं दशकं वेणुगानवर्णनं तद्वपुर्नवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्तं। वीक्षसं मुहुरन्वहं श्रियः
मन्मथोन्मथितमानसाः क्रमात् त्वद्विलोकनरतास्ततस्ततः कास्तवनसे हिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयः तद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरतः त्वद्विलासकथयाभिरेमिरे काननादमतिवान् भवानपि स्निग्धपादपतले व्यत्यया कलितपादमास्थितः प्रत्यपूरयत वेणुनालिकाम् मारबाणधृतखेचरीकुलम् निर्विकार पशुपक्षिमण्द्रावणम् च दृशतामपि प्रभो तावकौ व्यजनि वेणुपूजितम् वेणुरन्ध्रतरलाङ्गुलीदलम् तालसञ्चलित पल्लवम् तत्स्थितं तव परोक्षमप्यहो सौविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्क भवदङ्गदर्शिनीः केचन मृगान् पशूनपि तत्पदप्रणयि काननान् च ताः धन्य धन्यमति नन्वमानयन् आपिबेयमधुरं कदा वेणुभुक्तरसशेषमेकदा दूरतो बत कृतं दुराशयेत्याकुला मुहुरि मास्तमामुहन् प्रत्यहं च पुनरित्थमङ्गनाः चित्तयोनिजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम् रागस्तावज्जायते हि स्वभावात् मोक्षोपायो यत्न तस्यान्न वा स्यात् तासां द्वेकं तद्वयल्लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेश इति श्रीमन्नारायणीये वेणुगानवर्णनं नाम 59तमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ षष्टितमं दशकं गोपीवस्त्रापहरणवर्णनम् मदनातुरचेतसोन्वहं भवदङ्घ्रिपयदास्य काम्यया यमुना तडसीमिसैकतीं सरलाक्षो गिरिजां समार्चितन् तव नाम गतारता समं सृदुषः प्रादरुपागदान्नदीम् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति इति मासमुपाहितौ व्रताः तरलाक्षीरविवीक्ष्यथा भवान् करुणामृतुलो नदीतटं समयासीदनुग्रहचया नियमावसितौ निजाम्बरम् तदसीमन्यवमुच्यतस्तदा यमुना जलकेलनाकुलाः पुरतस्त्वमवलोक्य लज्जिताः कृपयानमिताननास्वतः वनिता स्वम्बरजालमन्तिके निहितं परिगृह्य भूरुहः विडबन् त्वन्तरसाधिरूढवान् इह तावदुपेत्य नीयतां वसनौ वस्त्रुदुषो यतायतम् इति नर्ममृतस्मिते त्वयि ध्रुवदिव्यामुमुहे वधूजनैः अयि जीवचिरं किशोरनग तव दासीरवशीकरोषि किं प्रदिशाम्बरमम्बुजे क्षणे युदितत्वं स्मितमेव दत्तवान् अधिरुह्य ततं कृताञ्जलिः परिशुद्धा स्वकति निरीक्षताः वसनान्यखिलान्यनुग्रहं पुनरेवङ्गिरमभ्यदामुदा विदितन्ननुवो मनीषितं
वदितारद्विगयोग्यमुत्तरम् यमुना पुलिने सचन्द्रिकाः क्षणदायित्यबलात्वमूचिवान् उपकर्ण्य भवन्मुखच्युतम् मधुनिष्यन्ति वचो मृगीदृशः प्रणयादयिवीच्य वीक्ष्यते वदनाब्जं च नगैर्गृहङ्गताः इति नन्मनुगृह्य वल्लवीः विपिनान्तेषु पुरेव सञ्चरन् करुणाशिशिरो हरे हर त्वरया मे सकलामयावलिम् इति श्रीमन्नारायणीये गोपीवस्त्रापहरणवर्णनं नाम षष्टितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते। अथ एकषष्टितमं दशकं यज्वपत्न्युद्धरणवर्णनम् ततश्च वृन्दावनतोऽतिदूरतः वनं गतस्त्वं खलु गोपगोकुलैः हृदन्तरे भक्ततरद्विजाङ्गनाः कदम्बकानुग्रहणाग्रहौ वहन् ततो निरीक्ष्या शरणे वनान्तरे किशोरलोकं क्षुधितं तृषाकुलम् अदूरतो यज्ञपरान् द्विजान् प्रति व्यसर्जयो दीदिवियाचनायतान् गतेष्वथोतेष्वभिधाय तेऽभिधां कुमारकेष्वोदनयाचिषु प्रभो श्रुतिस्थिरा अप्यभिनिर्युरश्रुतिं न किञ्चिदूचुश्च महीसुरोत्तमाः अनादरात् खिन्नधियो हि बालकाः समाययुर्युक्तमिदं हि यज्वसु चिरादभक्ताः खलु ते महीसुराः कथं हि भक्तन् त्वयि तैः समर्प्यते निवेदयद्वं गृहिणी जनाय मां दिशेयुरन्नं करुणाकुला इमाः इति स्मिताद्रं भवतेरितागताः ते दारकादारजनय्ययाचिरे गृहीतनाम्नि त्वयि सम्भ्रमाकुलाः चतुर्विधं भोज्य रसं प्रगृह्यताः चिरन्तृतत्त्वप्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तूर्णमायुयुः विलोलपिञ्चञ्चिकुरे कपोलयोः समुल्लसत्कुण्डलमाद्रमीक्षिते निधाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं समलोकयन्तताः तदा च काचित् त्वदुपागमोद्यता गृहीतहस्ता दयितेन यज्वनां तदैव सञ्चिन्त्य भवन्तमञ्जसा विवेश कैवल्य महोकृतिन्यसौ आदाय भोज्याननुगृह्यताः पुनः त्वदङ्गसङ्गस्पृहयोज्जतीर्गृहं विलोक्य यज्ञाय विसर्जयन्निमाः चकर्त भर्तॄनपि तास्वगर्हणान् निरूप्य दोषन् निजमङ्गनाजने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्धतत्त्वैस्त्वमभिधृतो विद्विजैः मरुत्पुराधीश निरुन्धि मे गदान् इति श्रीमन्नारायणीये यज्वपत्न्युद्धरणवर्णनं नाम एकषष्टितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।